व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य प्रथमपादस्य तत्रापि द्वितीयाह्निकस्य व्याख्यानं चलति। अद्य तत्र च दीयते कार्यं भवत् व्युष्टादिभ्यो अनुप्रवचनादिभ्यश्च ऐकागारिकट चौरे आकालिकडाद्यन्तवचने एतेषां सूत्राणां विचारः भवति। तत्रादौ तत्र च दीयते कार्यं भवत् इस सूत्रस्य विषये काशिकाकारः विचारयति यत् तत्र इति सप्तमी समर्थात् कालवाचिनः प्रातिपदिकात् अर्थात सप्तम्यन्तात् प्रातिपदिकात् कालवाचिनः प्रातिपदिकात् दीयते कार्यम् इत्येतयोः अर्थयोः भववत् प्रत्ययः भवति। यथा तत्र भवः इति सूत्रेण भवे अर्थः प्रत्ययः भवति तद्वत् अत्रापि प्रत्ययः भवति। यथा मासे भवं मासिकम् अत्र मास शब्दात् कालवाचकात् भवार्थे अत्र ठञ् प्रत्ययः भवति तेन मासिकम् इति रूपं जायते। एवं संवत्सरे भवं सांवत्सरिकं प्रवृषे भवं अत्र प्राविषेण्यः अत्र प्राविशब्दात् अत्र ण्य प्रत्यय कृते सति प्राविषेण्यम् इति भवति। वसन्ते भवं वासन्तिकं वासन्तम् एवं हैमनं हैमन्तं हैमन्तिकं शारदम् एते अत्र तत् निर्दिष्टाः प्रत्ययाः अत्र भवन्ति। तेन एतानि उदाहरणानि सिद्ध्यन्ते। अत्र भवत् इत्यत्र यः वत् प्रत्ययः वर्तते सः सर्वसादृश्यार्थः सर्वस्य सादृश्यस्य बोधनार्थः। अत्र वस्तुतः योग विभागः करणीयः। तत्र च दीयते कार्यं भवत् इत्यत्र तत्र दीयते इति एकः योगः यज्ञाख्येभ्यः इति अत्र अनुवृत्तिर्भवति। तस्य च दक्षिणा यज्ञाख्येभ्यः इत्यस्मात् सूत्रात् तेन यज्ञाख्य शब्दादपि अत्र प्रत्ययः भवति। तेन अग्निष्टोमे भवम् आग्निष्टोमिकं भक्तम् इति जायते। एवं राजसूये भवं राजसूयिकं वाजपेय वाजपेयिकम् इत्यादि रूपाणि सिद्ध्यन्ते। कालाधिकरस्य पूर्णाः अवधिः अतः परम सामान्येन प्रत्यय विधानम् अतः कालवाचिनः भवति। एवं रूपेण अत्र एतस्य व्याख्यानम् अत्र काशिकाकारेण विहितम्। भाष्यकारः तस्मिन् विषये विचारयति यत् कार्यग्रहणम् अनर्थकं तत्र भवेन कृतत्वात्। सूत्रे कार्यग्रहणं न करणीयं तत्र
तत्र च दीयते भववत् इत्येव सूत्रं स्यात्। कार्यग्रहणस्य आवश्यकता नास्ति। यतो हि यदा भववत् भवति, भवत् कार्यं भवति, तदा तु भवत् इत्यनेनैव सर्वं कृतं स्यात्। कार्य इति ग्रहणम् अनर्थकं वर्तते इति भगवतः भाष्यकारस्य तात्पर्यं। पार्थिककारस्य च कार्यग्रहणम् अनर्थकं तत्र भवेन कृतत्वात्। कार्यग्रहणम् अनर्थकं किं कारणं? तत्र भवेन कृतत्वात्। यदि मासे कार्यं मासे भवं तद्भवति, तत्र भवः इति सूत्रेणैव सर्वं सिद्ध्यति। एतद् विषये कैयटः लिखति, दीयते कार्यम् इत्येतयोः अर्थयोः कालवाचिभ्यः भववत् प्रत्ययः भवन्ति इति सूत्रार्थः। तत्र कार्यस्य भवे अंतर्भावादेव प्रत्ययानां सिद्धिं मत्वा अत्र कार्यग्रहणम् अनर्थकम् इति शंकितं वर्तते। अत्र भाष्यकारः अग्रेपि तथैव वक्ति, किमिदं भवान् कार्यग्रहणे प्रत्याचष्टे न पुनः दीयते ग्रहणमपि। यदा कार्यग्रहणस्य प्रत्याख्यानं भवान् करोति, तथैव दीयते इति ग्रहणस्यापि प्रत्याख्यानं करणीयमस्ति। तस्य विषये कथं भवान् न चिन्तयति? यथैव हि यन्मासे कार्यं तन्मासे भवं भवति, एवं यदपि मासे दीयते तदि मासे भवं भवति। अर्थात कार्यं व्यासात् दानं वास्यात्। चेत् मासे भवति तत्सर्वं मासभवं भवति। तो मासे भवं भवति चेत् तत्र भवः इत्येव सिद्धम्। एतस्य सूत्रस्य का आवश्यकता वर्तते पृथक्तया करणस्य? एतद् विषये उच्यते, न सिद्ध्यति न तन्मासे दीयते। अर्थात दीयते इति विषये न भवितुमर्हति। कथमिति चेत् तन्मासे न दीयते, तन्मासे न दीयते, किं तर्हि मासे गते दीयते, मासस्य अनन्तरं दीयते। कथा मासे गतं दीयते, मासे दीयते इत्यर्थः। एवं तर्हि औपश्लेषिकम् अधिकरणं विज्ञास्यते। औपश्लेषिकम् अधिकरणं विज्ञास्यते, तेन तस्य स्वरूपं स्यात्। मासे अतिक्रान्ते यदीयते तस्य मासे औपश्लेषिकम् अधिकरणम् इति मत्वा तत्र भाव इत्यनेन विसिद्धम्। अत्र कारक प्रकरणे गौणस्यापि संज्ञा भवति इत्युक्त्या अत्र सिद्धं भवति। अतः दीयते इत्यस्यापि आवश्यकता न वर्तते इति कस्यचित् कथनं वर्तते। अनेन आयातम् अत्र दीयते इति ग्रहणं तु आवश्यकं, यतो हि मासान्ते दीयते इति कृत्वा यद्यपि औपश्लेषिकम् अधिकरणं मत्वा तथा कर्तुं शक्यते। यतो हि मासे अतिक्रान्ते यद्दीयते तस्य मासे इतोपश्लेषिकं तत्र भाव इत्यनेन सिद्धम्। यतो हि कारकप्रकरणे गौणस्यापि संज्ञा भवति। अत्र अनया रीत्या तत्र दीयते कार्यं भवति इति सूत्रे दीयते इत्यस्य कार्यम् इत्यस्य उभयोः प्रत्याख्यानं भवति। तथापि मासे भवम् इत्युक्ते तत्र यत्किञ्चित् मासे भवं तस्य सर्वस्यापि ग्रहणं स्यात्। तत्र अन्याः याः क्रियाः सन्ति तासामपि ग्रहणं स्यात्। इष्यते च यत् कार्यं वर्तते तस्यैव ग्रहणं स्यात्, अन्यस्य भवस्य ग्रहणं न भवेत् इति कृत्वा कार्यमित्यपि आवश्यकं वर्तते। एवमेव दीयते इत्यत्रापि दीयते इत्यनेन यद्यपि मासान्ते दीयते इति कृत्वा मासे भवं तन्न भवितुमर्हति इति कृत्वा अत्र दीयते इत्यावश्यकम् इति भाष्यकारः एतत् समर्थनं विदधाति। किन्तु औपश्लेषिकरणमत्वा तत्र गौणाधिकरणम् आदाय तथा कर्तुं शक्यते। तथापि मुख्ये कार्ये सम्पत्तये गौणकार्य विधानमपि अनुचितम् एव इति कृत्वा दीयते इत्यस्यापि ग्रहणम् आवश्यकं प्रतिभाति। फलमुख गौरवस्यापि दोषत्वात् तत्र
दीयते इति कार्यम इत्यस्य पाठेपि न दोषः इति वक्तुं शक्यते। किन्तु यदा लाघवदृष्ट्या विचार्यते तदा अनयोः दीयते कार्ये इति पदयोः प्रत्याख्यानम् अत्र भवति कथञ्चित् वार्तिककाररीत्या भाष्यकाररीत्या। किन्तु यदा पाणिनिदृष्ट्या विचार्यते तदा कार्यम् इत्यस्यापि ग्रहणं भवति। अन्याः क्रियाः मासभावाः याः सन्ति तासां वारणाय तासाम् अग्रहणाय अथ च दीयते इत्यस्यापि आवश्यकता भवति। यतोहि तत्र आरोपितं गौणत्वमादाय ग्रहणं न स्यात्, मुख्यमेव अधिकरणमादाय ग्रहणं स्यात् इति तत्र जघन्यवृत्ति स्वीकारे कविवा दोषाच्च दीयते ग्रहणम् आवश्यकम् इति भाष्यकारेण सूच्यते इति वक्तुं पारयामः। अग्रे भाष्यकारः एतद्विषये किञ्चित् भिन्नं वदति। एवं तर्हि योग विभागोत्तर कालमिदं पठितव्यं। यतोहि अत्र योग विभागः अत्र भवति, तत्र उत्तरकालमिदं पठितं वर्तते। तस्य योग विभागस्य स्वरूपं कथं स्यात्? तस्य दक्षिणा याज्ञेयेभ्यः इति सूत्रात् तत्र च दीयते इत्यत्र अनुवर्तनं भवति इति एकः योगः भवति। तस्य दक्षिणा यज्ञाकेभ्यः तत्र च दीयते ततः कार्यं भवत् कालात्। एवं रूपेण अत्र योग विभागः क्रियते। प्रश्नः भवति योग विभागस्य का आवश्यकता वर्तते, अनेन किं स्यात्? तदा उच्यते दीयते अत्र प्रत्यय विध्यर्थम दीयते इत्युपात्तं न तु अतिदेशार्थम। अर्थात दीयते इति प्रत्यय विधानार्थम वर्तते। तत्र भवत् इति तत्र न संबध्यते इत्यर्थः। प्रत्यय विध्यर्थम दीयते इत्युपात्तं न तु अतिदेशार्थम। तेन अग्निष्टोमे दीयते आग्निष्टोमिकं भक्तम् इत्यपि सिद्धं भवति। केचित् इत्यादिना किञ्चिन् मतं प्रदर्शयति। अत्र प्रदीपकारः सः कथयति दीयमानस्य भवत् कृतयज्ञेभ्यः इत्यादि सिद्धं क्षमतां दीयमानस्य भवत्वात् कृतयज्ञेभ्यः इति ठञ् सिद्धः इति तत् अयुक्तम् व्याख्यातव्यनाम्नः इति तत्र अनुवर्तनात् तदेव कार्यग्रहणमेव वार्तिकृता अत्र प्रत्याख्यातम्। प्राग्वतेः संख्या पूर्वपदानाम् इति वचनात् द्वयोः वाजपेयोः दीयते द्वै वाजपेयिकं पेयिकं यत्रापि योगः वा ठञ् सिद्ध्यति। एवं रूपेण अत्र कश्चन विचारः कैयटेन नागेशभट्टेन भाष्यकारेण वार्तिककारेण च कृतो वर्तते। अग्रे सूत्रमस्ति व्युष्टादिभ्योण इति। व्युष्टादिभ्योण इति सूत्रविषये अत्र काशिकाकारः वदति यत् व्युष्टादिभ्योण इति सूत्रेपि तत्र इत्यस्य दीयते इत्यस्य कार्यम् इत्यस्य च अनुवर्तनं भवति। तेन सप्तम्यन्तेभ्यः व्युष्टादिगणपठितेभ्यः प्रातिपदिकेभ्यः दीयते कार्यम् इत्यनयोः अर्थयोः अणप्रत्ययः भवति। व्युष्टे दीयते कार्यं वा इति वैयुष्टम्, नित्ये दीयते कार्यं वा नैत्यम्। एवं रूपेण अत्र प्रयोगः सिद्ध्यति। वैयुष्टम् इत्यत्र ऐजागमः भवति आदिवृद्धिस्थाने नैवाभ्यां पदान्तपूर्वताभ्याम् ऐच् इति सूत्रेण तेन वैयुष्टम् इति रूपं जायते। नैत्यम् इति तु आदिवृद्धौ सत्यामेव भवति। अणप्रकरणे अग्निपदादिभ्य उपसंख्यानम्
अण प्रकरणे अग्निपदादि शब्देभ्यः अपि अण प्रत्ययस्य उपसंख्यानं करणीयम् तेन अग्निपदे दीयते कार्यं वा आग्निपदं पीलुमूले दीयते कार्यं वा पैलुमूलम् अत्र ग्रंथकारः एतस्मिन् विषये अत्र विचारयति यत् आग्निपदं पैलुमूलं पदं यद् वर्तते तस्य सिद्धये अण प्रकरणे अग्निपदादिभ्यो उपसंख्यानं वार्तिकं करणीयं वा न वा करणीयम् तदा उच्यते किं वक्तव्यम् उच्यते न वक्तव्यम् अत्रैव ते पठितव्याः तेषाम् अत्रैव पाठः स्यात् अर्थात् अत्र दुष्टादिगणे एव अग्निपदादीनामपि पाठः स्वीकरणीयः भवेत् दुष्ट नित्य निष्क्रमण प्रवेशन तीर्थ संभ्रम आस्तरण संग्राम संघात अग्निपद पीलमूल प्रवास उपसंक्रमण इत्यादि एते दुष्टादयः भवन्ति तो अत्रैव अग्निपद शब्दस्य पीलुमूल इत्यादि शब्दस्य पाठः स्वीकरणीयः तेन न कश्चित् दोषः भवति अग्रे तावत् अत्र भाष्यदृष्ट्या वयं विचारयामः भाष्यकारः अत्र किं विचारयति भाष्यकारः कथयति अणप्रकरणे अग्निपदादिभ्यो उपसंख्यानम् अणप्रकरणे अग्निपदादिभ्यो उपसंख्यानं करणीयम् अर्थात् अग्निपदादानपि ग्रहणम् अत्र विष्टादिगणे करणीयम् इत्यर्थः तेन अग्निपदादिशब्देभ्यः अपि अणप्रत्ययः भवति फलतः त्रीणि इमानि ग्रहणानि भवन्ति विष्टादिभ्यो अण समयस्तदस्य प्राप्तं ऋतो रण प्रयोजनं विशाखा शाठादण मंथदंडयो एतानि त्रीणि इमानि अग्रहणानि इमानि अणग्रहणानि अणार्थम् एतेषां ग्रहणम् अत्र करणीयम् अविशेषाः सर्वत्र तत्र अत्र लिखति भाष्यकारः तत्र न ज्ञायते कत्रस्मिन् अणप्रकरणे अग्निपदादिभ्यः उपसंख्यानं कस्मिन् प्रकरणे अग्निपदादीनां ग्रहणं करणीयं स्यात् इत्यस्य विषये ज्ञानं नास्ति अतः तस्य पृथक्तया ग्रहणं करणीयं यत् अणप्रकरणे अग्निपदादीनां ग्रहणं स्यात् इत्येवं चिन्तितम् भाष्यकारः कथयति अविशेषात् सर्वत्र अविशेषात् सामान्यात् इत्यर्थः सर्वत्र अर्थात् सर्वत्र प्राप्नोति तत्र विष्टादिभ्यो अण भवति इत्युक्ता अग्निपदादिभ्यश्च इति वक्तव्यम् अर्थात् विष्टादिगणपठितेभ्यः अण प्रत्ययः भवति अग्निपदादिभ्यश्च भवति अग्निपदे दीयते कार्यं वा अग्निपदम् अत्रैव पुनः विचार्यते यत् अग्निपदे दीयते कार्यं वा आग्निपदं पैलुमूलम् अत्र विष्टादिगणे पठितत्वात् अग्निपदादिभ्यः अत्र अणप्रत्ययः भवति एवमेव अत्रोच्यते यत् विष्टादिभ्यो अण भवति इत्युक्ता अग्निपदादिभ्यश्चेति वक्तव्यम् अर्थात् विष्टादिगणपठितेभ्यः प्रातिपदिकेभ्यः सप्तमेन्तेभ्यः दीयते इत्यर्थे कार्यम् इत्यर्थे अत्र अणप्रत्ययस्य विधानं भवति तत्र अग्निपदादीनामपि ग्रहणं करणीयं तेन तत्रापि भवेत् उपवस्ता प्राप्तः अस्य औपवस्त्रं प्राशिता प्राप्तः अस्य इति प्राशित्रं प्रयोजनं विशाखाषाढा दण मंथदंडनयोः अग्निपदादिभ्यश्च इति वक्तव्यम् अत्र एवं विचारः सञ्जातः यत् समस्त समयस्तदस्य प्राप्तं ऋतो रण अग्निपदादिभ्यश्चेति वक्तव्यम् तो अत्र
समयः तदस्य प्राप्तं ऋतोः अण् यथा अन्यत्र भवति तथैव अग्निपदादिभ्यः अपि स्यात्। यथा उपस्था प्राप्तः अस्य औपवस्त्रम्, प्राशितः प्राप्तः अस्य ग्रामस्य प्राशितग्रामः। एवं अत्र उपवस्था प्राप्तः अस्य इति औपवस्त्रं, प्राशितः प्राप्तः अस्य इति प्राश्चित्यम्। अत्र उपवस्त्र शब्दात् प्राशित्री शब्दात् अत्र अण् प्रत्यये कृते सति औपवस्त्रं प्राश्रित्यम् इति। तो एवं अत्र एतद् विषये तथा विचारः अत्र सञ्जातः। एवं प्राशिता प्राप्तः से प्राशित्रम् इति यत्र वर्तते। अत्रैव प्रयोजनं विशाखाषाढादण् मन्थदण्डयोः इति एतद्वार्तिकम् अन्यत्र पठितं वर्तते। तस्य अत्र चिन्तनमस्ति। प्रयोजनत्वात् विशाखा शब्दात् आषाढ शब्दात् अत्र विशाखा शब्दात् मन्थनार्थे, आषाढ शब्दात् अत्र दण्डनार्थे, अग्निपदस्य इति विचारः। तो एवं अत्र प्रयोगोऽपि दत्तः वर्तते। अग्निपदादिभ्यश्चेति वक्तव्यम्। अत्र भाष्यकारः कहते अग्निपदादिगण पठितेभ्यः शब्देभ्यः अत्र कार्यं भवति। चूडा प्रयोजनम् अस्य इति विग्रहे चूडा शब्दात् तत्र अण् प्रत्यये कृते सति चौडम् इति भवति। एवं श्रद्धा प्रयोजनम् अस्ति विग्रहे श्रद्धा शब्दात् अण् प्रत्यये कृते सति श्राद्धम् इति रूपेण निष्पद्यते। इत्थम् एतत् सूत्रं व्याख्यातवान् भाष्यकारः। अग्रे तावत् सूत्रं वर्तते अनुप्रवचनादिभ्यश्च। अनुप्रवचनादिभ्यश्च इति सूत्रविषये काशिकाकारः कथयति यत् अनुप्रवचनादिगण पठितेभ्यः प्रातिपदिकेभ्यः छः प्रत्ययः भवति तदस्य प्रयोजनम् इत्येतस्मिन् अर्थे। यतो हि एतस्मात् सूत्रात् प्राक् विशाखाषाढादण् मन्थदण्डयोः इति वर्तते। ततः पूर्वं च तो अत्रैव अयं विचारः कृतः वर्तते यत् अनुप्रवचनादिगण पठिते प्रातिपदिकेभ्यः छः प्रत्ययः भवति तत् अस्य प्रयोजनम् इत्येतस्मिन् अर्थविषये। एतत्सूत्रं ठञ् प्रत्ययस्य अपवादः भवति। अनुप्रवचनं प्रयोजनम् अस्य इति अनुप्रवचनीयं छः प्रत्यये कृते सति अनुप्रवचने उपस्थापनं प्रयोजनम् अस्य इति उपस्थापनीयं। वेशी पुच्छी एवं विषि पूरी पति रूहि प्रकृतेरनात्म पूर्व पदात् दुपसंख्यानम् इति वार्तिकम् अत्र भाष्यकार दृष्ट्या अत्र पठितं वर्तते। तो अत्र प्रवेश विषये पूरण विषये आरोहण विषये च अत्र छः प्रत्ययस्य उपसंख्यानं भवति। यथा गृह प्रवेशनं प्रयोजनम् अस्य इति विषये अत्र गृह प्रवेशन शब्दात् तत्र छः प्रत्यये कृते सति गृह प्रवेशनीयम् इति भवति। एवं प्रपापूरणं प्रयोजनम् अस्य इति विग्रहे प्रपापूरण शब्दात् छः प्रत्यये कृते सति प्रपापूरणीयम् इति भवति। अश्वप्रतपनं प्रपतनम् इत्यत्र अश्वप्रपतनं प्रयोजनम् अस्य इति विग्रहे छः प्रत्यये सति अश्वप्रपतनीयम् इति भवति। एवं प्रासादारोहणं प्रयोजनम् अस्य इति विग्रहे अत्र छः प्रत्यये कृते सति प्रासादारोहणीय इति भवति। अग्रे तावत् अत्र वार्तिकं वर्तते स्वर्गादिभ्यः यद् वक्तव्यं स्वर्गादि पठितेभ्यः यत् प्रत्ययः भवति। स्वर्गः प्रयोजनम् अस्य इति स्वर्गं, यशः प्रयोजनं यस्य इति यशस्यम्। एवं
अत्र किं भवति स्वर्गादिगणपठितेभ्यः शब्देभ्यः यत् प्रत्ययः भवति तेन स्वर्गे स्वर्गः प्रयोजनम् अस्ति इति स्वर्गं, यशः प्रयोजनम् अस्ति इति यशस्यम्, आयुः प्रयोजनम् अस्ति इति आयुष्यं, कामः प्रयोजनम् अस्ति इति काम्यं, धनं प्रयोजनम् अस्ति इति धन्यम्। तो एवं अत्र चिन्तितमस्ति। अग्रे तावत् उच्यते पुण्याः वाचनादिभ्यो लुग वक्तव्य। पुण्याः वाचनं प्रयोजनम् अस्ति इति विग्रहे अत्र यः प्रत्ययः भवति अण प्रत्ययः तस्य लुक भवति अनेन वार्तिकेन। स्वस्ति वाचनं शांति वाचनं तत्रापि ते शांति वाचनं प्रयोजनम् अस्ति शांति वाचनं, स्वस्ति वाचनं प्रयोजनम् अस्ति स्वस्ति वाचनम्। अत्र छः प्रत्ययः भवति तस्य लुक भवति। अत्र अनुप्रवचनादिगणे अनुप्रवचन उत्थापन प्रवेशन अनुलेप अनुप्रवेशन उत्थापन संवेशन अनुप्रवेशन अनुबंधन अनुबंध अनुवचन अनुवादन अनुवादन अनुवासन आरंभ माण एवं एतेषां शब्दानां साधुत्वाय एतद् वचनं कल्पितं वर्तते। येन सर्वं सिद्ध्यति यत् किञ्चिदपि शब्दविषयः वर्तते। एतस्मिन् विषये अत्र भाष्यकारः कथयति छ प्रकरणे निश पूरि पदि रुहि प्रकृतेरनात् स पूर्वपदादुपसंख्यान। अर्थात छ प्रकरणे विष धातु पूर्व धातु पद धातु रुह धातु एतेषां धातूनां प्रकृतेः अनात् सपूर्व पदात् उपसंख्यान। तो विष धातु इत्यस्य प्रयोगः वर्तते गेहानुप्रवेशनीयम्। गेहे अनुप्रवेशनीयम् इति गेहः प्रवेशनीयम्। एवं अश्वप्रपदनीयम् अत्र वर्तते। अश्वस्य प्रदापनत्वम् अत्र एवं विग्रहादि कृते सति अत्र कार्यं भवति। येन अत्र सर्वेषामपि तेषाम् अत्र उच्यते। अत्र विषये गेहानुप्रवेशनीयं, पूर्वविषये प्रपापूरणीयं, गेहानुप्रवेशः प्रवेशनं प्रयोजनम् अस्य, प्रपापूरणं प्रयोजनम् अस्य, गोप्रपदनं प्रवचनम् अस्य, अश्वप्रपदनम् अत्र प्रयोजनम् अस्य, प्रसादस्य आरोहणं प्रयोजनम् अस्ति इति विग्रहेषु सर्वत्र अत्र छ प्रत्ययः भवति। अग्रे तावत् स्वर्गादिभ्यो यति इति वार्तिकं स्वर्गादिगण पठितेभ्यः शब्देभ्यः यत् प्रत्ययः भवति। स्वर्गे स्वर्गः प्रयोजनम् अस्य, धनं प्रयोजनम् अस्य, यशः प्रयोजनम् अस्य, आयुः प्रयोजनम् अस्य। अत्र यत् प्रत्यये कृते सति स्वर्ग्यं धन्यं यशस्यम् आयुष्यम् इति प्रयोगाः सिद्ध्यन्ते। पुण्यः वाचनादिभ्यः लुक्, पुण्यः वाचनादिभ्यः लुक् वक्तव्यः। पुण्यः वाचनं शान्ति वाचनं स्वस्ति वाचनम् एतेषाम् एवम् अग्रे तावत् अत्र उच्यते पुण्याः वाचनादिभ्यः लुक्। पुण्याः वाचनादिभ्यः कृतः यः प्रत्ययः तस्य लुक् भवति। पुण्याः वाचनं कार्यं यस्य इति विग्रहे यः प्रत्ययः विधीयते तस्य अनेन लुक् अपि भवति। तो एवं यत्र सूत्रे विचारः वर्तते।
पुण्याः वाचनं शान्तिवाचनं स्वस्तिवाचनं। पुण्याः वाचनं प्रयोजनमस्य, शान्तिवाचनं प्रयोजनमस्य, स्वस्तिवाचनं प्रयोजनमस्य। अत्र छ प्रत्ययः भवति, तस्य लुक् भवति। पुण्याः वाचनादिभ्यः लुक् इति वार्तिकेन उक्तमत्र व्याख्यातम्। एवं अग्रे तावत् प्रयोजनमस्ति। अग्रे सूत्रमस्ति ऐकागारिकट् चौरे। ऐकागारिकट् चौरे इति विषये अत्र काशिकाकारः वदति यत् ऐकागारिकट् इति निपातनात् सिद्ध्यति। कस्मिन् अर्थे? चोरे अभिधीये। यदा चौर शब्दः तस्य अभिधेयः स्यात्। एकागारं प्रयोजनम् अस्ति इति ऐकागारिकः चौरः। ऐकागारिकी या चोरणी भवति, आज्ञा ऐकागारिकी भवति। एवं सर्वमपि कार्यम् अत्र तथा भवति। अर्थात् अत्र निपातनात् ऐकागारिकट् इति सर्वं सिद्ध्यति। तो एवं अत्र विचारः जायते। प्रश्नः भवति किमर्थं निदं निपात्यते यावता प्रयोजनम् इत्येव सिद्धम्। अर्थात् तत्र एतस्य निपातनस्य का आवश्यकता वर्तते? तत्र प्रयोजनम् इति सूत्रेणैव एतस्य सिद्धिः स्यात्। एकागारं प्रयोजनमस्य, ऐकागारिका चौरं प्रयोजनमस्य। अग्रे तावत् उच्यते यत् ऐकागारिकट् ग्रहणे यः अत्र शब्दः वर्तते अत्र यद् निपातनम् ऐकागारिके ऐकागारिकं भवति तस्य प्रयोजनं किमस्ति? उच्यते अत्र चौरे निपातना नियमार्थम अत्र एतद् वचनं वर्तते। तेन एकागारं प्रयोजनमस्य भिक्षोः इति अत्र ऐकागारिकः भिक्षु इति प्रयोगः न भवति। ऐकागारिकट् इति यः टकारः सः कार्यावधारणार्थः वर्तते। गिवेव भवति न इत् स्वरः इति तस्य कथनं वर्तते। तो एवं अत्र विचारः एतस्य संजातः। अग्रे कार्यं वर्तते टकारः कार्यावधारणार्थः। कार्यावधारणता कार्यस्य निश्चयार्थेन टिति सति अत्र ङीप् प्रत्ययः भवति। कश्चन अन्यः प्रत्ययः न भवति। ङीवे भवति नञित् स्वरः। अपरे पुनः इकट प्रत्ययं वृद्धिं च मत्वा निपातयन्ति। क्वचित् क्वचित् इकट अत्र ऐकागारिकट् चौरे इत्यत्र इकट प्रत्ययं मन्यन्ते केचन। तेन निपातनात् तस्य सिद्धिं कुर्वन्ति। तो इत्थम् एतस्य सूत्रस्य विषये विचारः आगतः। अत्र एतस्य सूत्रस्य विषये अत्र भाष्यकारः केवलम् एकमेव वार्तिकम् अत्र प्रस्तौति। तस्य व्याख्यानं च विदधाति। एकागारकात् निपातनानर्थक्यं ठञ् प्रकरणात्। एकागारिकः इति निपातनात् अयं प्रयोगः न साध्यते सूत्रेण, अपितु अत्र एतस्य निपातनं क्रियते। तत् वाञ्छन् यत्र एतस्य विषये एतत् स्वरूपं वर्तते यत् ठञ् प्रकरणात् अत्र स्वेच्छया स्ववाञ्छया अत्र प्रयोगः सिद्धः करणीयः, निपातनात् सिद्धः न करणीयः इति एतदर्थम्। अतः एकागारकात् निपातनम् अनर्थकम्। किं कारणं? ठञ् प्रकरणात्। ठञ् प्रकरणस्यत्वात्। ठञ् प्रकृतः सः अनुवर्तते।
तो सः ठः प्रकृतः अनुवर्तते। इदं तर्हि प्रयोजनं चोरयित् वक्ष्यामि। एवं रीत्या अग्रे तावत् उच्यते अत्रैव इदं तर्हि प्रयोजनं चोर इति वक्ष्यामि इह मा भूत ऐकागारिकं प्रयोजनस्य भिक्षो इति प्रतिपादितव्ये। यद् एतावत् प्रयोजनं एकागारा चौरे इत्येव ब्रूयात् इति संपूर्ण सूत्रं कथं कृतं वर्तते। एवं ऐकागारिकट् इति विषये अत्र व्याख्यानं जातम्। अनेन ज्ञायते यत् ऐकागारिकट् इत्यत्र अत्र ऐकागारिकः एकागार शब्दात् कट् प्रत्ययं स्वीकृत्य ऐकागारिकः इति प्रयोगः साधनीयः इति एतस्य चौरार्थे एवं रूपेण अत्र सिद्ध्यते। अग्रे सूत्रं वर्तते आकालिकडाद्यन्तवचने। एतस्य तात्पर्यं काशिकाकारः वदति आकालिकट् इति निपात्यते आद्यन्तवचने। समानकाल शब्दस्य आकाल शब्दः आदेशः समाने काले भवः या समाने काले दीयते इति विषये अत्र समानकाल शब्दस्य अत्र आकाल शब्दः इति आदेशः आद्यन्तयोश्चैतद् विशेषणम् इकट् प्रत्ययः अत्र निपात्यते। समानकालावद्यन्तवयवस्य प्रयोजनम् इति आकालिकः स्तनयित्नुः आकालिकी अत्र विद्युत् एवं अत्र भवितुं शक्नोति। तो एवं रूपेण अत्र विचारः अत्र संजातः वर्तते। समान शब्दात् आद्यन्तौ अस्य आकालिकः स्तनयित्नुः समानकालौ आद्यन्तौ अस्य इति आकालिकः स्तनयित्नुः आकालिकी विद्युत् अत्र जन्मना तुल्यकाल विनाशा उत्पादानन्तरं विनाशिनी इत्यर्थ एतत्सूत्रं वर्तते। आकालाट्ठश्च अत्र चकाराट् ठञ् प्रत्ययो विभोदे ठन् प्रत्ययः ठञ् प्रत्ययः। तो आकालिका विद्युत् अत्र ठञ् प्रत्ययः ठञः पूर्णः अवधिः अर्थात् ठञ् इत्यस्य अनुवृत्तिः अग्रे न भवति इत्यर्थः। एवं विचारः अत्र संजातः काशिका दृष्ट्या। भाष्यकारः अत्र विचारयति आकालात् निपातनानर्थक्यं ठञ् प्रकरणं। ठञ् प्रकरणस्य अर्थात् आकालिक इति निपातनम् अत्र अनुचितं वर्तते। आकालात् निपातनम् अर्थकं किं करणं किं कारणात् अत्र ठञ् प्रकरणात् ठञ् प्रकृतः सः अनुवर्तिष्यते। अत्र ठञ् सति आकालिकः इति रूपं जायते। इदं तर्हि प्रयोजनं एतस्मिन् विशेषे निपातनं करिष्यामि समानकालस्य आद्यन्तौ आद्यन्तविवक्षायां समानकालस्य आद्यन्तविवक्षायाम् एतन्निपातनं भवति इत्येव वक्तुं शक्यते। अग्रे तावत् आकालात् ठंश्च इत्युक्तम्। आकालकात् ठंश्च वक्तव्यम् अर्थात् ठप् प्रत्ययः भवति। आकालकात् ठंश्च अर्थात् ठन् प्रत्यय होते आकालिकी आकालिका इति रूपद्वयं सिद्ध्यति। यदा ठञ् प्रत्यय तदा आकालिकी यदा ठन् प्रत्यय तदा आकालिका इति रूपद्वयं सिद्ध्यति। आकाल शब्द व्युत्पत्ति प्रदर्शिता तथा स्वार्थे ठन् प्रत्ययः चकारात् ठञ् प्रत्ययः इति एवं अत्र विचारणीयम्। यः अर्थः पूर्वं प्रदर्शितः स एव अत्र प्रकृत्यर्थः अत्र एतस्य भवति। तो एवं रीत्या एतस्य सूत्रस्यापि अत्र व्याख्यानं सम्पन्नम्। समयः सञ्जातः तत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।